नमो नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नार। सर्वकारेण स्पष्टीकृतं यत् पश्चिमएष्या सङ्कटकालेऽपि देशस्य विद्युत्सम्बद्धा याचना सफलतापूर्वकं पूरिता। नवदेहल्याम् आयोजिते आन्तर्मन्त्रालयस्तरीये कार्यक्रमे विद्युत् मन्त्रालयस्य अतिरिक्त सचिवः पीयूष सिंहः अवदत् यत् सर्वाणि औष्णिक विद्युत् यन्त्राणि पूर्णसामर्थ्येन कार्यं कुर्वन्ति। सहैव तेषां पार्श्वे पर्याप्तः कृष्णाङ्गारः भण्डारः विद्यते। तेन विशेषतः उल्लेखितं यत् आगामि त्रिमासाभ्यन्तरे औष्णिक सौर पवन जल विद्युत् क्षेत्रेषु 22,000 मेगावाट् परिमितं नूतनोर्जा क्षमतां योजयितुं सर्वकारस्य योजना वर्तते। पेट्रोलियम प्राकृतिक गैस मंत्री हरदीप सिंह पुरी वर्यः अवदत् यत् कतर देशः भारतस्य विश्वसनीय ऊर्जा आपूर्तिकर्तृरूपेण स्वस्य प्रतिबद्धतां पुनः दृढीकृतम्। दोहा नगरे साद शेरिदा अल काबी इत्यनेन सह वार्तायाः अनन्तरं प्रवदन् श्री पुरी अवदत् यत् उभौ पक्षौ ऊर्जा व्यापार निवेश जनसम्पर्कादीनां सामरिक सम्बन्धानां च पूर्णस्थितेः समीक्षाम् अकुर्वताम्। उपराष्ट्रपति सीपी राधाकृष्णन् इत्यसौ नवदिल्ल्यां सिन्धी भाषायाः भारतस्य संविधानस्य नवीनतमं संस्करणं विमुक्तवान्। अत्रावसरे भाषमाणः श्री राधाकृष्णन् इत्येषः अवदत् यत् सिन्धी भाषा विश्वस्य प्राचीनतमासु मधुरतमासु भाषासु अन्यतमा वर्तते। सः विशेषतः उल्लेखितवान् यत् भारतस्य स्वतन्त्रतायाः परं प्रथमतया देवनागरी लिप्यां भारतीय संविधानस्य सिन्धी संस्करणं प्रकाशितम्। उपराष्ट्रपतिः प्रावोचत् यत् प्रधानमन्त्रिणा नरेन्द्र मोदिना एतस्य पवित्राभिलेखस्य विविधासु भाषासु उपलब्धतायै विशेष प्रयत्नः विहितः। अनेन पदक्षेपेण प्रत्येके नागरिकाः स्वभाषया देशस्य आदर्शान् सम्यक् अवगन्तुं समर्थाः भविष्यन्ति। विदेश मंत्री एस जयशंकरः अवदत् यत् पश्चिमेष्या सङ्कटकाले ऊर्जा सुरक्षां वर्धयितुं भारतं मारिशस् देशेन सह तैल ईंधन आपूर्ति सन्धिं करोति। पोर्ट लुइस नगरे भाषमाणः सः समुद्रीय स्वास्थ्य शिक्षा सहकारेण सह द्वैपाक्षिक सम्बन्धेषु प्रगतिम् अधोरेखितवान्। अपि च भारतीय सार्वजनिक उपक्रमः मारिशस् देशस्य प्रथमतरण सौर परियोजनायाः विकासं कुर्वन् अस्ति इत्यपि अवोचत्। राज्यसभा अध्यक्षेण सीपी राधाकृष्णन् वर्येण नवनामाङ्किताया हरिवंश वर्याय बिहार राज्यस्य मुख्यमन्त्रिणे नीतीश कुमारस्य च शपथग्रहणं कारितम्। केन्द्रीय गृहमन्त्री भारतीय जनता पार्टी दलस्य वरिष्ठ नेता अमित शाह पश्चिम बंगालस्य विधानसभा निर्वाचनेभ्यः दलस्य संकल्पपत्रं प्रकाशयत्। अस्मिन् संकल्पपत्रे भाजपा दलेन प्रतिश्रुतं यत् राज्ये सत्ता प्राप्तेः षण्मासाभ्यन्तरे एव सप्तम वेतन आयोगः समान नागरिक संहिता च प्रवर्तयिष्यते। ह्यः चम्पारन् सत्याग्रहस्य अष्टोत्तर-100तमः वार्षिकोत्सवः आसीत् यत् महात्मा गान्धिनः नेतृत्वे भारतस्य स्वातन्त्र्यसङ्ग्रामस्य निर्णायकः क्षणः आसीत्। 17-ऊनविंशतिशततमे वर्षे अस्मिन् एव दिने बिहारस्य चम्पारण मण्डले नीलोत्पादक कृषकाणां सङ्कटं परिहर्तुम् आन्दोलनं प्रारब्धम्। ये ब्रिटिश प्रशासनस्य उत्पीडकानां नात्मकं टिङ्खाथिया व्यवस्थायाः अन्तर्गतं नीलोत्यस्य कृषिकार्यः बाधिताः। महात्मा गान्धी वर्यः अस्य प्रदेशस्य भ्रमणं कृत्वा कृषकाणां दुर्दशायाः विस्तृतम् अन्वेषणं कृतवान्। सर्वोच्च न्यायालयेन केन्द्र सर्वकारं प्रति जाति जनगणना स्थगयितुं निर्दिश्यमाना याचिका निरस्तीकृता। मुख्य न्यायाधीश सूर्यकान्तस्य न्यायमूर्ति जयमल्य भागची इत्यस्य सहैव न्यायमूर्ति विपुल पंचोली इत्यस्य पीठेन च एषा याचिका निरस्तीकृता।
भारत अमेरिका देशौ पैक्स सिलिका इत्यनेन सह व्यापक आर्थिक प्राविधिक सहयोगं वर्धयितुं सहमतिं प्रकटितवन्तौ। बैडमिण्टन एशिया चैम्पियनशिप प्रतियोगितायाम् आयुष शेट्टी इत्येषः पुरुष एकल क्रीडायाम् उपान्त्यचक्रीयचरणे प्रविष्टवान् इति वार्ताः। धन्यवादाः।